इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। आदौ मुख्य वार्ताः। पीएम केयर्स फंड इत्यनेन कोषेन द्वाविंशति कोट्यधिक त्रि अर्बुद रूप्यकाणां डीआरडीओ विकसित ऑक्सीकेयर प्रणाल्याः सार्ध एकलक्ष विभागस्य विपणनं स्वीकृतिः प्रदत्ता। केन्द्रीय मन्त्रिमण्डलेन एडवांस केमिस्ट्री सेल बैटरी संग्रहणाय एकशत कोट्यधिकाष्टदश सहस्र रूप्यकाणां परिव्ययस्य उत्पादन आधारित प्रोत्साहन योजनां स्वीकृतिः प्रस्ताविता। सर्वकारेण कोविड प्रबन्धनाय वैदेशिक सहायतां तीव्रगत्या स्वीकृत्य आवंटयित्वा च राज्येषु केन्द्रशासित प्रदेशेषु च चिकित्सा व्यवस्था सुदृढीकृता। केन्द्रीय स्वास्थ्यमन्त्रिणा कोविड सूच्यौषध प्रदानाभियानस्य प्रगतेः समीक्षायै सप्तराज्याणाम् एकस्य केन्द्रशासित प्रदेशस्य च स्वास्थ्य मुख्यमन्त्रिभिः साकम् उपवेशनमेकं विहितम्। भारते कोविड संक्रमण प्रकरणेषु अपचिति अंकिता। साम्प्रतं महामार्या स्वस्थता मिति प्रवर्ध्य 83.04 मिता पंजीकृता। प्रियाः श्रोतारः, समस्तेऽपि देशे पुनः समेधमानेन विकराल कोरोना संक्रमणेन जनसामान्याः भयाकुलाः दरीदृश्यन्ते। अतः भवन्तः प्रार्थ्यन्ते यत् सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु। अतः असावधानतां नैव आचरन्तु, सहैव सुरक्षायाः संकल्पत्रयं नूनमेव परिपालयन्तु। मुखनासिकावरकं सन्धारयन्तु, दैहिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, यतोहि औषधमपि समवधानतापि। इदानीं वार्ताः विशदीकृत्य। पीएम केयर्स फंड इत्यनेन कोषेन द्वाविंशति कोट्यधिक त्रि अर्बुद रूप्यकाणां डीआरडीओ विकसित ऑक्सी केयर प्रणाल्याः सार्धैक लक्ष विभागस्य विपणनं स्वीकृतिः प्रदत्ता। अवधेयास्पदं वर्तते यत् ऑक्सी केयर SPO2 इति आधारिता प्रणाली वर्तते, या रोगिणां प्रदीयमानं प्राणवायुं नियन्त्रितं करोति। एवञ्च इयं प्रणाली जनान् हाइपोक्सिया स्थितौ गमनात् निवारयति। हाइपोक्सियाया स्थितिः रोगिणां कृते मृत्योः सादृशः अस्ति। अस्याः प्रणाल्याः विकास डीआरडी इत्यस्य बेंगलुरुस्थ रक्षा जैव अभियांत्रिकी एवं इलेक्ट्रोमेडिकल प्रयोगशालायाम् अभवत्। स्वदेशे विकसिता इयं प्रणाली व्यवहारिकी अत्यधिक उपयोगिनी चा अस्ति, या रोगिणां उपचारक्रियायां प्रभाविरूपेण कार्यं करिष्यति। केन्द्रीय मन्त्रिमण्डलेन अद्य विद्युत ऊर्जा संग्रहणस्य उन्नत प्रौद्योगिक एडवांस केमिस्ट्री सेल बैटरी संग्रहणाय एकशत कोट्यधिक अष्टादश सहस्र रूप्यकाणां परिव्ययस्य उत्पादन आधारित प्रोत्साहन योजना स्वीकृतिः प्रस्ताविता। नवदेहल्यां मन्त्रिमण्डल उपवेशनानन्तरं सूचना प्रसारण मन्त्री प्रकाश जावडेकरः प्रोक्तवान् यत् इयं योजना ईंधनस्य आयाते निर्भरताम् अल्पं करिष्यति, अपि च बैटरी संग्रहण उपकरणस्य स्वदेश उत्पादनं संवर्धयिष्यति। सर्वकारेण कोविड प्रबन्धनाय वैदेशिक सहायतां तीव्रगत्या स्वीकृत्य आवंटयित्वा च राज्येषु केन्द्रशासित प्रदेशेषु च चिकित्सा व्यवस्था सुदृढीकृता। मन्त्रालयेन विज्ञापितं यत् विभिन्नेभ्यः देशेभ्यः समागतं सहायतां समुचितरूपेण वितरणं कृत्वा सुव्यवस्थित सर्वकारीय तन्त्रस्य माध्यमेन सहयोगं कुर्वन्ति। केन्द्रीय स्वास्थ्य मन्त्री डॉ हर्षवर्धनः ह्यः सप्तराज्याणाम् एकस्य केन्द्रशासित प्रदेशस्य च मुख्यमन्त्रिभिः साकम् उपवेशनं निधाय कोविड 19 सूच्यौषधाभियानस्य समीक्षां विहितवान्। एतेषु राज्येषु उत्तराखण्ड, हरियाणा, पंजाब, बिहार, झारखण्ड, ओडिशा, तेलंगाना, जम्मू कश्मीराः सम्मिलिताः आसन्। डॉ हर्षवर्धनेन इदमपि प्रोक्तं यत् सर्वकारः देशे सूच्यौषध उत्पादनाय तीव्रगत्या कार्यं निष्पादयति। इति वार्ताः।